तामर शिरस्तटे रत्न दीप्ति तोया विभासी चरणा भुजयोग्मीसम अर्हन्ति मुन्नति पदे पदे माभिनामे तन्मूर्ति सोदभिषेक विधिं करेसि। अथ पौर्वाणिक देववंदनायां पूर्वाचार्य सुकृच्छार्थं भाव पूजा बंधन स्तव समेतं श्री पंच महागुरु भक्ति पुरस्कार कुर्व्यं मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योगा तत्रैव मुज्जल धिया कुसुमं क्षिपामि दिव्य पुष्पांजलि क्षिपामि। श्री कीटक्लप्ते विशदाक्षतोदयी श्री प्रस्तरे पूर्ण शशांक कल्पै श्रीवर्तके चंद्रमसीति वार्तां सत्यापयन्ति श्रियां लिखामि। ओम ह्रीं हरं श्रीकारलेखनं निवं कम्रं पावनं पूर्णकारणं स्थापयामि परं पीठं जिनस्नाय भक्तिदा। ओम ह्रीं श्री परम पीठ स्थापनं करोमि। जिसने चंदन का उपयोग किए चामर सुदर्पण पीठ कुंभ तलध्वजा तप निवारक भूषिताग्रे वर्धस्य नंद जय पाठ पदाभिलेभे सिंहासने जिन भवन्त महं श्रयामि। विश्वादिसुभिरान्तान् जन्माप्तौ जिन चर्चितान् स्थापयामि अभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धरतीनाथ भगवान पांडुशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। हाँ, इस सिंहासन नमोस्तु नमोस्तु भगवान। चारोरेन्द्र क्षीराब्धिवारिभिरपो रय दुग्ध कोमं ताशां दृशानिव विभावयथार्णयीयान् संस्थापये कुसुम चंदन भूषिताग्रान् शात कुंभे कुंभोधान क्षीराब्धिस्तु पूरितान् स्थापयामि जिनस्नाने चंदनादि सुचर्चितान्। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनं करोमि। आदिगानै वादेत्रपुर जयेश विकला प्रशस्तै उद्गीयमान जगति पतिकीर्ति मेना पीठस्तरे वशुविधा चरयोल्लसामि। ओम ह्रीं स्फुटिताय जिनाय अर्घं निर्पामति स्वाहा। निगडै रपिहीन तप्त गत्वापि भक्ति भषदा परमादिदेव त्वं सीय कल्मष गणोन् मथनाय देव शुद्धोदके रविनयामि महाभिषेकम्। ओम ह्रीं श्रीं क्लीं ऐं अर्हं बं मं हं शं तं पं बं बं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावय द्रावय नमो रते भगवते श्रीमते पवित्र तलजनचति स्वाहा। रखें कलश वादी वीरांतान जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि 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 वीरांतान जल निस्नापमिति स्वाहा। वीरांतान जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल निस्नापमिति स्वाहा। रखें, आगे बढ़ें। नाथम तव जिनेन्द्रम सुरेन्द्रै रविशमाप्तम स्नातकम स्नापय यद विश्वारा विदुना प्रधातु भुक्ति सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल निस्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिते स्वाहा। रखें जिसने विश्वादि वीरांतान जल स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान जल स्नापमिते स्वाहा। वहिंदर शरीर विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। खाली करें जल्दी से, पूरा पूरा खाली करें। ओम ह्रीं अरम सुगंधित वपु विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम सुद्रहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम मलमूत्र रहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम अतुलबल विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम हितमित वचन सहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम श्वेतरक्त विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम अष्टाधिक सहस्र लक्षण विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम समचतुः संस्थान विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम वज्र वृषभ नारद सेनन विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम स्वच्छता विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम आकाश गमन विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम चतुर्मुख विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम दया दृष्टि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम उपसर्ग रहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम कबलाहार रहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम संपूर्ण कला विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम नक्केश वृद्धि रहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम अपलक दृष्टि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम छाया रहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम सर्वभाषा विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम मैत्री भाव विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दिशा निर्मलता विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। आगे बढ़ो। जलन स्वामते स्वाहा। ओम ह्रीं अरम सर्व ऋतु फलित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम निर्मल भूमि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम स्वर्ण कमल विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम सुगंधित पवन विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम जयध्वनि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम गंधोदक वृष्टि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम कंटक भूरहित विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम पंचास्सर विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम धर्म चक्र विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम अष्टमंगल विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम अशोक वृक्ष विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम सिंहासन विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम भामंडल विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम छत्रत्रय विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम चतुष्षष्टि चामर विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम पुष्प वृष्टि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दुंदुभि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दिव्य ध्वनि विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अनंत दर्शन विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अनंत सुख विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अनंत बल विशेषण युक्त श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अवधि ज्ञान बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अनंत ज्ञान बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय नमः। जलन स्वामते स्वाहा। ओम ह्रीं अरम केवल ज्ञान बुद्धिन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम कोष्ठ बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम पदानुशारण बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम सभिन्न स्रोतत्व बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दूरस्पर्शत्व बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दूरघ्राणत्व बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दूरदर्शित्व बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय जलन नमः। स्वामते स्वाहा। ओम ह्रीं अरम दूरश्रवणत्व बुद्धि ऋद्धिक श्री मनीषवितनाथ जिनेन्द्राय। जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं दश पूर्वित बुद्धिरिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं चतुर्दश पूर्वित बुद्धिरिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं अष्टांग महानिमित्त बुद्धिरिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। ओम ह्रीं हरं प्रत्येक बुद्धिरिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं बाधित बुद्धिरिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं अणिमा विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं महिमा विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं लघिमा विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं गरिमा विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं प्राप्ति विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं पराक्रम विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। आगे अशित विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं शत विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं अप्रतिघात विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं अंतर्ध्यान विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं कामरूप विक्रियारिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं नवस्थलक गामिचाणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं जलचारणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं जंघाचारणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं फलपुष्पचारणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं अग्निधूम चारणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं मेघधाराचारणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं तंतुचारण क्रियानिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं ज्योतिषाणिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं मरुच्चारण क्रियानिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं उग्रतप्रिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं दीप्तितप्रिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं तप्ततप्रिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं महातप्रिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं घोरतप्रिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं घोर पराक्रम तप्रिद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। आगे बढ़े श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं मन वचन काय त्रिवृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं आमोर्ष और शिशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं छैलौषिशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं जल्लौषिशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं मल्लौषिशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं विप्रोत्सौषिशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं सर्वौषिशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं मुख निर्विसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं दृष्टि निर्विसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं आसी विसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं दृष्टि विसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं क्षीर विशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं मदस्राविरसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं अमृतस्राविरसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं सर्पिस्राविशुद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। ओम ह्रीं हरं क्षीण महानसृद्धिक श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। अंतिम कलश, अंतिम कलश। ओम ह्रीं हरं क्षीण महालय रिद्धि युक्त श्री मनुष्योत्नाथ जिनेन्द्राय नमः। जनिष्वन्ति स्वाहा। मुकुट वाले अरहं वं मम हं शं तं पं वं वं मं मं हं हं शं शं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां ध्रीं ध्रीं द्रावै द्रावै नमोरते भगवते श्रीमते। ओम ह्रीं क्रौं मं पापं खण्डय खण्डय जय जय दय दय पच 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 पचै छां छीं छूं छे छै चौं चौं छों छं छा छीं ह्रां ह्रीं ह्रूं ह्रीं ह्रौं ह्रूं ह्रूं ह्रं ह्रा द्रां द्रीं द्रावै द्रावै। नमो हृते भगवते श्रीमते ठाठ। अस्माकं भारतवर्ष में जितने आचार्य मुनि आरिका छुल्लक छुल्लिका संग समस्त आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्यसिद्ध्यार्थं षड्गुणार्थं श्रीमद्भगवत सर्वक परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रावक श्रेष्ठी अजय कुमार जी, श्रीमती ममता जी, नमन जी, प्रियांशी जी, जतिन जी, पन्नवी जी, जन दिल्ली परिवार श्रेष्ठी सतीश जी, डाली जी, निपुण जी, राधिका जी, कान जी, श्वेता जी, आयन जी, रजनीश जी, मुकेश जी, सुधा जी, अंकुश जी, सिप्रा जी, पीयूष जी, राहुल जी, अद्विक जी, अभिक जी, मयंक जी, आकांक्षा जी, लक्ष्मी जी, समस्त परिवार दिल्ली के लिए मंगल श्रेष्ठी वैभव जी, श्रीमती नेहा जी, आदित्य जी, आयन जी, प्रिशा जी, दिल्ली परिवार के लिए मंगल श्रेष्ठी आनंद जी, पूनम जी, मयंक जी, सोनम जी, रजत जी, दीपाली जी, अद्विक जी, पार्श्वी जी, दिल्ली परिवार मंगलमय शुभकामना। श्रेष्ठी पारुल जैन पंकज जन्मदिन की बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी लक्ष्मी नारायण जी, जयकुमार जी, सरोज देवी जी, अक्षय जैन, छावड़ा परिवार सूरत निवासना, अभिषेक जैन को जन्मदिन की बहुत बहुत मंगलमय शुभकामना। श्रेष्ठी के ज्ञानचंद जैन, स्वास्थ्यावतन धर्मचंद जी, पवन जी, प्रदीप जी, संजय, दिलीप जी, काला परिवार किशनगंज बिहार निवासना। श्रेष्ठी जीवनलाल जी जैन स्वास्थ्य लाभार्थम, श्रीमती आशा जी स्वास्थ्य लाभार्थम, स्वप्निल जी, सोनल जी, परियोल जी, मानसुख नारायण, सोनिल जी, अंकिता जी, हत्या जी, कृष्णा जी, चौका परिवार वंडा के लिए मंगलमय शुभकामना। श्रेष्ठी संजय जी, श्रीमती जिग्ना जी, पूर्वी जी, हरिता जी, अनल अनव जी, केनिल जी, बड़ोदरा परिवार के मंगल श्रेष्ठ श्रीमान रमेश चंद जी, अनीता जी, मनीष जी, ज्योति जी, अपूर जी, मुक्ति जी, कल्पना जी, माना जी, मिष्टी जी, रत्ने जी, कामना जी, असर के परिवार विदिशा के लिए बहुत बहुत मंगलमय शुभ। शांति भट्टारक पान प्रसादा सद्धर्म श्री बलायु आरोग्यैश्वर्य विवृद्धिरस्तु सद्धर्म सशिष्य वर्षवर्गा प्रसन्तुनः। ओम वृष्माद श्री वर्धमान पर्यंत चतुर्विंशतिरंतु भगवंत सर्वज्ञ परमंगल नाम दिया। समस्त शांत्यारा परिवारे मित्र च सिद्धिं तन्वन्तु सद्धर्म कार्य मित्र च सिद्धिं प्रच्छन्तु नः। ओम नमो हृते भगवते श्रीमते श्रीमत्मासीतंकराय श्रीमद्रत्न तिरुपाय दिव्य तेजोमूर्ताय प्रभामंडल मंडिताय द्वादश गण सताय अनंत चतुष्टय सहिताय समोसरण केवल ज्ञान लक्ष्मी सुभिताय तद्दोषरिताय षट्चत्वारि गुण सहिताय परमेष्टि परम पवित्राय सम्यक ज्ञान स्वयं वे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमहि व्याप्त अनंत ज्ञान दर्शन में सुखदाय तिलोक शंकराय सत्य ज्ञानाय ब्रह्मण भरत फणामंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुर्संगोपसर्ग विनाशनाय घाति कर्म शंकराय अजराय अस्माकं श्रावक श्रेष्ठ अजय कुमार जी, श्रीमती ममता जी, नमन जी, प्रियांशी जी, जतिन पनवी जी, प्राची जी, दिल्ली परिवार मंगल श्रेष्ठी श्रीमान सतीश जी, डाली जी, निपुण जी, राधिका जी, कान जी, श्वेता जी, आयन जी, राजेश जी, मयंक जी, आकांक्षित लक्ष्मी जी, समस्त दिल्ली में मुकेश जी, सुधा जी, अंकुश जी, पिसपरा जी, प्रियोल जी, पीयूष जी, राहुल जी, अश्विक जी, अविक जी, समस्त दिल्ली परिवार शुभकामना। श्रेष्ठी वैभव जी, श्रीमती नेहा जी, आदित्य जी, आयन जी, प्रिशा जी, दिल्ली परिवार शुभकामना। श्रेष्ठी आनंद जी, पूनम जी, मयंक जी, सोनम जी, रजत जी, दीपाली जी, अद्विक जी, पार्श्वी जी, समस्त दिल्ली परिवार के लिए बहुत बहुत मंगलमय शुभकामना। कुमारी शमिता जैन आरोग्यार्थम शीघ्र स्वास्थ्य समस्त प्रकार की विघ्न बाधन गरिमा जैन स्वास्थ्यार्थम समस्त प्रकार की विघ्न बाधन निवारणार्थम श्रेष्ठी रूबी जैन सूर्यनगर परिवार के लिए मंगलमय शुभकामना। श्रेष्ठी जीवनलाल जी स्वास्थ्यार्थम आशा जी जैन स्वास्थ्यम स्वप्निल जी, सोनल जी, परियोल जी, मानसुख सोनिल जी, अंकिता जी, चैत्य जी, कृष्णा जी, चौका परिवार मंडा सागर के लिए शुभकामना। पारुल जैन पंकज जन्मदिन की बहुत बहुत मंगल। लखनऊ दिमाशा प्रमोद जैन, करुणा जैन, प्रांजल जैन, समस्त परिवार के लिए मंगलमय शुभकामना। लक्ष्मी नारायण जी, जयकुमार जी, सरोज देवी जी, अक्षय जी, छावड़ा परिवार सूरत के लिए शुभकामना। अभिषेक जैन के जन्मदिन की मंगलमय शुभकामना। ज्ञानचंद जी जैन स्वास्थ्यावर्तम धर्मचंद जी, पवन जी, प्रदीप जी, संजय जी, दिलीप जी, काला परिवार किशनगंज बिहार के लिए मंगल। संजय जी, श्रीमती जिग्ना जी, पूर्वी जी, हरिता जी, अनव जी, कैनल जी, बड़ोदरा पर श्री रमेश चंद जी, अनीता जी, मनीष जी, ज्योति जी, अपूर जी, मुक्ति जी, कल्पना जी, मानस जी, मिष्टी जी, रत्न जी, कामना जी, वर्षे विदिशा परिवार के लिए मंगल। समस्त तीर्थरक्षक, समस्त गौरक्षक, समस्त विधानकर्ता परिवार के लिए मंगल। जिनका जन्मदिन उनके लिए शुभकामना, जिनकी विवाह वर्षगांठ उनके लिए, किसी परिवार को रोगी या दुखी किसी प्रकार से कष्ट में शीघ्र स्वास्थ्य की मंगल। जो भी टीवी और व्हाट्सएप के माध्यम से ज्ञानोदय की शांति समस्त परिवार के लिए मंगल शुभकामना। व्याधिं घिनन्तु व्याधिं घिनन्तु व्याधिं घिनन्तु। श्रीजनविष्म अस्माकं सेवकानां सर्वदोष रोग शोक भय पीड़ा विनाशनं भवतु। ओम नमो हृते भगवते श्रीमते श्रीमत्पासितंकराय श्रीमद्रत्नतुरुपाय दिव्य तेजोमूर्तये क्षण दोषाय देवमूर्ति बताय नमः। श्री शांतिनाथाय शांतराय सर्व विनाशनाय सर्वगपत विनाशनाय सर्पर्क छत्रभद्र विनाशनाय सर्वरिष्ट शांतिकराय ओम ह्रां ह्रीं ह्रूं ह्रौरास्यौ सनमं मम सर्वविघ्न शांतिं कुरु कुरु मम तुष्टिं कुरु कुरु मम पुष्टिं कुरु कुरु स्वाहा। मम कामं रति कामं बलि कामं क्रोधं पापं वैरं च अग्नि बाह्य भयं सर्व शत्रु विघ्नं सर्वोपसर्गं सर्व विघ्नं राज भयं सर्व चोर दुष्ट भयं सर्व सिख सिंहादि भयं ग्रह भयं दोष व्याधिं डामरं च सर्परमन्त्रं सर्वात्मघातं परघातं च स्थूलरोगं कुक्षिरोगं अक्षिरोगं सर्वरोगं जलरोगं हृदयरोगं मधुरोगं कण्रोगं पंकजरोगं कैंसररोगं लंपिरोगं समस्त रोगं च सन्नरमारिं सर्वजस्सुगो महिष्मारिं सर्वासिधानविचतो गल्पत्र पुष्प फलमारिं सर्वाष्टमारिं सर्वक्रूरवैतां साक्नि डाक्नि भयानि सर्ववेदनीयं सर्वमोहनीयं सर्वास्मारिं अस्माकं श्रावक श्रेष्ठ अजय कुमार जी श्रीमती ममता जी नमन जी प्रियांशी जी धतिन पनबी जी प्राची जी दिल्ली परिवार के मंगलमय शुभकामना श्रेष्ठी सतीश जी डानी जी निपुण जी राधिका जी एकांत जी श्वेता जी आयन जी रजनीश जी मुकेश जी सुधा जी अंकुश जी सिप्रा जी पीयूष जी राहुल जी अजबिक जी अभियुग जी मयंक जी आकांक्षा चक्षवी जी समस्त दिल्ली परिवार शुभकामना श्रेष्ठ श्रीमान वैभव जी श्रीमती नेहा जी आदित्य जी आयन जी प्रिशा जी समस्त दिल्ली परिवार शुभकामना श्रेष्ठ आनंद जी पूनम जी मयंक जी सोनम जी रजत जी दीपाली जी अद्विक जी समस्त पार्श्वी जी दिल्ली परिवार शुभकामना कुमारी शमिता जन आरोग्यार्थम शीघ्र स्वास्थ्य समस्त प्रकार की विघ्न बाधन गरिमाजन स्वास्थ्यार्थम समस्त प्रकार की विघ्न संयम दिल्ली परिवार की मंगलमय शुभकामना रूबी जन सूर्यनगर परिवार के लिए बहुत बहुत मंगलमय शुभकामना संजय जी श्रीमती जिग्ना जी पूर्वी जी हरिता जी अनव जी केनेल जी समस्त परिवार बड़ोदरा वालों के लिए मंगल शुभकामना रमेश चंद जी अनिता जी मनीष जी ज्योति जी अपूर्व जी मुक्ति जी कल्पना जी मानव जी मिष्टी जी रत्नेश जी कामना जी वैशाखी विदिशा परिवार के लिए बहुत बहुत मंगल श्रेष्ठ जीवनलाल जी स्वात लावर्तम आशा जी स्वातम स्वप्निल जी सोनल जी परियोल जी मनसुख सोनील जी पिताजी चैत्य जी कृष्ण चौका परिवार बंडा सागर जी अक्तिछा then doctor Meenakshi Jain MBBS में सफलता की शुभकामना रजनी जैन दीपक जैन दयानंद सिंह कॉलेज डिपोस्टिंग सर्विस कंटिन्यू के मंगल शुभकामना एवं चाइल्ड केयर लीव के लिए मंगल शुभकामना बिमला जी अजिता साथ समस्त परिवार के लिए मंगलमय शुभकामना मनीषा निमिष शाह ऑपरेशन सफलता तो अमेरिका के लिए बहुत बहुत शुभकामना पारुल जैन पंकज जन्मदिन की बहुत बहुत मंगलमय शुभकामना श्रीमान प्रमोद जी श्रीमती करुणा जी प्रांजल जी समस्त परिवार लखनऊ के बहुत बहुत मंगल लक्ष्मीनारायण जी जयकुमार जी सरोज देवी जी अक्षय जी छावड़ा परिवार सूरत के लिए शुभकामना अभिषेक जी के जन्मदिन की मंगल से ज्ञानचंद जी जैन सात लाभार्थम धर्मचंद जी पवन जी प्रदीप जी संजय जी दिलीप जी काला परिवार बिहार किशनगंज के लिए मंगलमय शुभकामना अशुभ करजन दुखानी अशुभ करजन दुखानी अशुभ करजन दुखानी दुष्टन कृतान मंत्र तंत्र दृष्टि मिष्टि छल छिद्र दोषान सर्व दुष्ट देव दानव वीर नर सिंह के दोषान सराष्ट्रकुलीन नाग जनित विषयानि स्थावर जंगम वृश्चिक सर्पादि कर दोषान षष्टि हस्तपत कर दोषान पशत्वाटन विद्वेषन मोहन वशीकरण दोषान ओम ह्रीं असम सिद्धिगंबर जन ज्ञानोदिति छितनारी प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाणकानंद सनन संपन्नार्थम चक्रम विक्रम सत्य तेजो बल सौर शांति पूरा पूरा सर जीवानंद सर जनानंद सर भव्यानंद सर गोकुलानंद सर राजानंद सर ग्राम नगर खेट करवट मट्ट पत्तन संवानंद सर्वानंदनम कुरु कुरु स्वाहा यस सुखम त्रिश्लोकेषु व्याधि वर्षम वर्जितम अभ्यम छरोग सश्रेस्तु विधेयते श्री शांतिरस्तु श्रीमस्तु जयोस्तु नित्यमारोग्यमस्तु अस्माकं समस्त शांतिहारा परिवार के मंगलमय शुभकामना तुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु गोत्र धन्धानि सदा सन्तु सद्धर्म श्री बल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा ओम ह्रीं श्रीं क्रीं ऐं मरमस्य अवसनात् विद्यायण वरिन्ताणं रं सर्व शान्तिं कुरु कुरु स्वाहा आयुर्वल्लिविलासं सकल सुखफलिद्राधिल्पं धीरं वीरं शरीरं निरुपमां नृत्यच्छत्कीर्तिं शुद्धिं वृद्धिं समृद्धि प्रतिदिदुच्चै प्रतापं कान्तिं शान्तिं समाधि वृत्तता जगत्मामुत्तमां शान्तिधारा शान्तिधारा शान्तिहारा सम्पूजिकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्ति भगवज्जिनेन्द्र करोतु शान्ति भगवज्जिनेन्द्र करोतु शान्ति भगवज्जिनेन्द्र। छत्र।